ॐ शारदा गुरुभ्यो नमो नमः ॐ श्रीगुरुवायुरपाचरणम् दशकम् एवत् रुक्मिणीहरणम् बलसमेतबलानुगदो भवान् पुरमगाहद भीष्मकमानिदः द्विजसुदं तु दुपागमवादिनं धृतरसा तरसा भुवनकान्दमवेक्ष्य भवद्भोः नृपसुतस्य निशम्य च चेष्टितं विपुलखेदजुषाम्बुरवासिनां सरुदैरुदैरगमन्निषा तदनुवन्दिरुमिन्दुमुखी शिवां विहितमङ्गलभूषणभासुरा निरगमद्भवदर्पितजीविदा स्वपुरदः पुरदः सुपडावृताः कुलवधूभिरुपेद्य कुमारिका, गिरिसुधां परिपूज्य च सादरं मुहुरया च तत्पदपङ्कजे निपतिजा पतितां तव समवलोक, समवलोककुतूहलसङ्गुले नृभगुले निभृतं त्वयि च स्थिरे नृपसुधा निरगा गिरिजालयात् सुरुचिरं रुचिरञ्चिददिङ्मुखा भुवनमोहनरूपरुजा तदा विवचिदाखिलराजकदम्बया त्वमपि देवकटाक्षविमोचनैः प्रमदया मदयाञ्च कृशे मनाग् कोनु गमिष्यसि चन्द्रमुगीरितां सरसमेत्यकरेण हरं क्षणाद् समधिरोप्यरथं त्वमपाकृहृदाः भुवि ततो विदतो निनदो द्विषां कोनु गदपशुपालयिति क्रोधा कृतरणायदुभिश्चिदा नृपाः न तु भवानुतचाल्यदतैरहो सुनगै सुनगैरिवकेसरी तदनुरुग्णमागधमाघवे वदमुपेक्ष निबध्य विरूपयन् हृदमदं परिमुच्यबलोक्तिभिः पुरमया रमया सहकन्दया नवसमागमले चितमानसां प्रणय अरमय खलु नादयथा सुगं प्रहसितां हसितं सुरसन्मुखीं विविधनर्मभिरेवमहर्निशं प्रमदमाकलयन् पुनरेकदा ऋजुमरेकिलवक्रगिराभवान् दधिरोलदाम् तदधिगैरधलाळनकौशलैः प्रणयिनीमधिगं सुखयन्य माम् अयि मुकुन्दभवच्चरिदान्यः प्रगददां जगदान्तिमपागुरो ॐ श्रीकृष्णपरब्रह्मणे नमो नमः ॐ श्रीगुरुवायरपाशरणं श्रीगुरुवायरपाशरणं श्रीगुरुवायरप्पाशरणम्